श्रीगुरुभ्यो नमः हरिः ॐ श्रीमते श्री निगमान्तमहादेशिकाय नमः श्रीमान्वेङ्कटनाधार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदाहृदि श्रीलक्ष्मीहयग्रीवसहस्रनामस्तोत्रम् श्रीमते रामानुजाय नमः श्रीलक्ष्मीहयग्रीवसहस्रनामस्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं सर्वविघ्नोपशान्तये यस्य विरदवक्त्राद्याः पारिषद्याः परश्यतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनं तमाश्रये श्रीकाश्यपेन तातमे श्रीहयग्रीवनाम्नाम् साहस्रमुत्तमम् अध्येतुम् जायते काङ्क्षात्तत्प्रसीद मयि प्रभो इति पृष्टस्तदोवाच ब्रह्मालोकपितामहः श्रेयसामपि चिश्रेयः कास्यपेह निशाम्पते अमत्या विहितं पापं मूलतो हि विनश्यति रहस्यानां रहस्यञ्च पावनाञ्च पावनम् प्रायश्चित्ते कृते तस्या कर्ता न भवेत् कामतस्तु कृते पापे प्रायश्चित्तशतेन च तन्ननश्यति तत्कर्ता व्यवहारस्य जायते एवम् दुरुपनोदानाम् बुद्धिपूर्वमहाम्नसाम् आवर्जनकराणामश्यन्ते आवर्जनकराणामप्यन्ते निष्कृतिरीरिता प्रणम्यमानसतया मन्त्ररत्नानुकीर्तनम् हंसनामसहस्रस्य पठनम् शिरसान्वहम् प्रणम्य भगवद्भक्तपादोदकनिषेवणम् तदेतत्त्रितयम् सर्वपापसङ्घातनाशनम् इतीदम् परमम् गुह्यम् हंसोऽहयशिरोहरिः वेदोपदेशसमये माम् निबोध्योपदिष्टवान् अनेन मन्थरत्रेण महास्विशिरसूहरेः सहस्रनामभिस्तुल्या निष्कृतिर्नेतराम् हसाम् अनन्यभगवद्भक्तपादोदकनिषेवणम् एतद्द्वयोपदेशाङ्गमादौ स्वीकार्यमिष्यते इत्युक्त्वानन्तगरुडविश्वक्सेन पदोदकम् आदौ माम् प्राशयन् अन्ते परिशुष्ये कृताम् हसे आत्मनो नाम साहस्रम् सर्षिच्छन्दोधिदैवतम् सञ्ज्ञासमुद्रिकाभेदम् मह्यम् साङ्गमुपादिशत् यथावत्तदिदम् वत्सा दद्याम् ते शृणुतत्त्वतः यत्प्राप्यात्यन्तिका वृत्तिनिवृत्त्या मोक्षमेष्यति हयास्य नाम साहस्य स्तोत्तराजस्य वैभवम् ऋषि श्रीमान विद्यामूर्ति विद्यामूर्तिः स्वयं हरिः देवता च स एव आस्या चन्दो नुष्टुप् इति श्रुतम् हम्सो हम्सो अमित्तेते बीजं शक्तिस्तु कीलकम् हसिं हम्सो हम अमित्तेते प्राज्ञव्या मनवस्त्रयः एकैकस्य दश संख्या विधीयते प्रणवत्रयवस्त्रम् स्यात्कवचम् श्रीश्रियो भवेत् श्रीविभूषण इत्येतत् हृदयं परिकीर्तितम् परोरजाः परं ब्रह्मेत्यपि योनिरुदाहृता ध्यानम् विद्या मूर्त्तिरिति विश्वात्मेति च गद्यते विश्वमङ्गलनाम्नोऽस्य विनियोगो यथारुचि भ्रूनेत्रस्रोत्रनासाहन्वोष्टतालूदरक्रमात् षोडशस्वरविन्यासो दक्षिणारम्भमिष्यते चिह्मातलेऽपि तन्मूले स्वरावञ्चौ च विन्यसेत् तदा तालुद्वयन्यासं सकामस्तु परित्यजेत् अयं हि विद्याकामानामाब्द्यस्त्वस्य भलैषिणाम् दोःपत्सख्यङ्गुली शीर्षे वर्गान्कचटतान्यसेत् पार्श्वयोस्तु सपभौ पृष्टो दरयोस्तु बभौ न्यसेत् मकारम् हृदये न्यस्य जीवे वा पञ्चविंशके नाभिपायुदरे गुह्ये यरलवान् विनिक्षिपेत् शशौकुण्डलयोः शीर्षे हारे च कटिसूत्रके सहो हृदब्जेहार्दे चलमापादसिखं न्यसेत् क्षञ्चशीर्षादिपादान्तं मातृकान्यास एषतु अस्य श्रीहयग्रीवसहस्रनामस्तोत्रमहामन्त्रस्य श्रीहयग्रीवऋषिः अनुष्टुप्छन्दः छन्दः श्रीहयग्रीवः परमात्मा देवता हंस इति बीजम् हंसोऽहमिति हम शक्तिः हंसां हंसीमिति कीलकम् ॐमित्यस्त्रम् श्रीः इति कवचम् श्रीविभूषण इति हृदयम् परो रजाः परब्रह्मेति योनिः विद्यामूर्तिर्विश्वात्मा इति ध्यानम् हंसामङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसूं मध्यमाभ्याम् नमः हंसोम् अनामिकाभ्यां नमः हंसौ कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः एवं हृदयादिन्यासः हंसां ज्ञानाय हृदयाय नमः हंसीम् ऐश्वर्याय शिरसे स्वाहा हंसूं शक्त्यै शिखायै वषट् हंसोऽबलाय कवचाय हुं हंसौ तेजसे नेत्राभ्यां वौषट् हंसः वीर्यास्त्राय भट् ओमिति दिग्बन्धः अथ मातृकान्यासः ॐ अं आं भ्रुवोः इं ईं नेत्रयोः उं उं श्रोत्रयोः रुं रूं नासिकयोः लुं लूं कपोलयोः एं ऐं वोष्टयोः ओं औं वो दन्तपङ्क्त्योः अं जिह्वातले अहः जिह्वामूले कवर्गं दक्षिणे बाहुमूले कूर्परे मणिबन्धे करतले हस्ताग्रे च वर्गं वामे <coughs> <coughs> बाहु मूले कूर्परे मणिबंधे करतले हस्ताग्रे टवर्गम टवर्गम दक्षिणे पादमूले जानुनि पादपार्शो पादतले पादाग्रे तवर्गम वामपादमूले जानुनि पादपार्श्व पादतले पादाग्रे पफौ पार्श्वयोः बभौ पृष्ठोदरयोः मं हृदि यं रं लं वं नाभौ पायौ उदरे गुह्ये शशौ हस्तयोः सहौ शीर्षे कट्यां लक्षौ हृदब्जे हार्दे इति मातृकान्या ध्यानम् विद्यामूर्तिम् अखण्डचन्द्रवलयश्वेतारविन्दस्थितम् हृद्याभं स्फटिकाद्रिनिर्मलतनम् विद्योतमानं श्रिया वामाङ्कस्थितवल्लभाम् प्रति सदा व्याख्यान्तमाम्नाय वा